श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं षष्ठः सर्गः। इतश्च लंकायां रावणो राक्षसैः सह युद्धे जयविषये मन्त्रयते। लंकायां तु कृतं कर्म घोरं दृष्ट्वा भयावहं राक्षसेन्द्रो हनुमता शक्रेणेव महात्मना अब्रवीत् राक्षसान् सर्वान् ह्रिया किञ्चिद्धवाङ्ग अवाङ्मुखः दर्शिता च प्रविष्टा च लंका दुष्प्रसहा पुरी तेन वा नरमात्रेण दृष्टा सीता च जानकी प्रासादो दर्शितश्चैत्यः प्रवरा राक्षसा हताः आविला च पुरी लंका सर्वा हनुमता कृता किं करिष्यामि भद्रं वः किं वो युक्तमनन्तरम् उच्यतां नः समर्थं यत् कृतं च सुहृतं भवेत् मन्त्रमूलं च विजयं प्रवदन्ति मनस्विनः तस्माद्वै रोचये मन्त्रं रामं प्रति महाबलाः त्रिविधाः पुरुषा लोके उत्तमाधममध्यमाः तेषां तु समवेतानां गुणदोषौ वदाम्यहम् मन्त्रस्त्रिभिर्हि संयुक्तः समर्थैर्मन्त्रनिर्णये मित्रैर्वापि समानार्थैर् बान्धवैरपि वाधिकैः मित्रैर्वापि समानार्थैर्बान्धवैरपि वाधिकैः सहितो मन्त्रयित्वा यः कर्मारम्भान् प्रवर्तयेत् दैवे च कुरुते यत्नं तमाहुः पुरुषोत्तमम् एकोर्थं विमृशेदेको धर्मे प्रकुरुते मनः एकः कार्याणि कुरुते तमाहुर्मध्यमं नरं गुणदोषो न निश्चित्य त्यक्त्वा दैवव्ययाश्रयं करिष्यामीति यः कार्यम् उपेक्षेत् स नराधमः यते मे पुरुषा नित्यम् उत्तमाधममध्यमाः एवं मन्त्रोऽपि विज्ञेय उत्तमाधममध्यमः एके ये ऐकमत्यमुपागम्य शास्त्रदृष्टेन चक्षुषाम् मन्त्रिणो यत्र निरतास्तमाहुर्मन्त्रमुत्तमम् ब्रह्वीरपि मतीर्गत्वा मन्त्रिणामर्थनिर्णयः पुनर् यत्रैकतां प्राप्तः स मन्त्रो मध्यमः स्मृतः अन्तोन्यमतिर्मास्थाय यत्र सम्प्रति भाष्यते न चैकमस्त्ये श्रेयोऽस्ति मन्त्रसोधम उच्यते तस्मात् सुमन्त्रितं साधु भवन्तो मतिसत्तमाः कार्यं सम्प्रतिपद्यन्ताम् एतत् कृत्यं मतं मम वानराणां हि धीराणां सहस्रै परिवारितः रामोऽभ्येति पुरीं लङ्काम् अस्माकमुपरोधकः तरिष्यति च सुव्यक्तं राघवः सागरं सुखं तरसा युक्तरूपेण सानुजः सबलानुगः समुद्र मुच्छोषयति वीर्येणान्यत् करोति वा तस्मिन्नेवं विधे कार्ये विरुद्धे वानरैः सह हितं पुरे च सैन्ये च सर्वं सम्मन्त्रयतां मम। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षष्ठः सर्गः।